उमापतिस्तोत्रम्। ब्रह्म उवाच अथ वृत्ते विवाहे तु भवस्यामित तेजसः प्रहर्षमतलं गत्वा देवाः शक्रपुरोगमाः तुष्टुवुर्वाग्भिराद्याभिः प्रणेमुस्ते महेश्वरं देवाः ऊचुः नमः पर्वतलिङ्गाय पर्वतेशाय वै नमः नमः पवनवेगाय विरूपायाजिताय च नमः क्लेशविनाशाय दात्रे च शुभसम्पदां नमो नीलशिखण्डाय अम्बिकापतये नमः नमः पवनरूपाय शतरूपाय वै नमः नमो भैरवरूपाय विरूपनयनाय च नमः सहस्रनेत्राय सहस्रचरणाय च नमो देववयस्यास्य वेदङ्गाय नमो नमः विष्टाम्बनाय शक्रस्य ब्राह्मोर्वेदङ्कुराय च चराचराधिपतये शमनाय नमो नमः सलिलाशयलिङ्गाय युगान्ताय नमो नमः नमः कपालमालाय कपालसूत्रधारिणे नमः कपालहस्ताय दण्डिने गदिने नमः नमः त्रैलोक्यनाथाय पशुलोकरताय च नमः खड्गग्रहस्थाय प्रमतार्तिहराय च नमो यज्ञशिरोहन्त्रे कृष्णकेशापहारिणे भगनेत्रनिपाताय पूष्णोदन्तहराय च नमः पिनाकशूलासिक गमुद्रधारिणे नमोऽस्तु कालकालाय तृतीयनयनाय च अन्तकान्तकृते चैव नमः पर्वतवासिने सुवर्णरेतसे चैव नमः कुण्डलधारिणे दैत्यानां योगनाशाय योगिनां गुरवे नमः शशाङ्कादित्यनेत्राय लाटनयनाय च नमः श्मशानस्तये श्मशानवरदाय च नमो दैवतनाथाय त्रयम्बकाय नमो नमः गृहस्थसाधवे नित्यं जटिले ब्रह्मचारिणे नमो मूढार्द्रमुण्डाय पशूनां पतये नमः सलिले तप्यमानाय योगेश्वर्यप्रदाय च नमः शान्ताय दान्ताय प्रलयोत्पत्तिकारिणे नमो ग्रहकर्त्रे च स्थितिकर्त्रे नमो नमः नमो रुद्राय वसव आदित्याय शिश्विने नमः नमः पित्रेत साङ्ख्याय विश्वे देवाय वै नमः नमः शर्वाय उग्राय शिवाय वरदाय च नमो भीमाय सेनान्ये पशूनां पते नमः शुचये वैरिहानाय सद्यो जाताय वै नमः महादेवाय चित्राय विचित्राय च वै नमः प्रधानाय प्रमेयाय कार्याय कारणाय च पुरुषाय नमस्तेस्तु पुरुषेच्छ चकाराय च नमः पुरुषसंयोग प्रधानगुणकारिणे प्रवर्तकाय प्रकृतेः पुरुषस्य च सर्वशः कृताकृतस्य सत्कर्त्रे फलसंयोगदाय च कालज्ञाय च सर्वेषां नमो नियमकारिणे नमो वैषम्यकर्त्रे च गुणां वृत्तिदाय च नमस्ते देवदेवेश नमस्ते भूतभावन शिवसौम्यमुखो द्रष्टुं भवसौम्यो हि नः प्रभो ब्रह्म उवाच एवं स भगवान् देवो जगत्पति रुमापतिः स्तूयमानः सुरैः सर्वैरमाराणिदमब्रवीत् श्रीशङ्कर उवाच द्रष्टुं सुखश्च सौम्यश्च देवनामस्मि भोः सुरा वरं वरयत चिप्रं दातास्मि तम संशयं ब्रह्म उवाच ततस्ते प्रणताः सर्वे सुरा ऊचु स्त्रीलोचनं देवः उवाच तवैव भगवन् हस्ते वरं येषो वतिष्ठितां यदा कार्यं तदा नस्त्वं दास्यसे वरमीप्सितं ब्रह्म उवाच येमस्त्वतिति तान् उक्त्वा विसृज्य च सुरान् हरः लोकांश्च प्रमतैः सार्धं विवेश भवनं स्वकं यस्तु हरोत्सवमद्भुतमेनं गायति दैवतविप्रसमक्षमं सोप्रतिरूपगणेशसमानो देहविपर्ययमेत्य सुखी स्यात् देवः उवाच नमः
पर्वतलिङ्गाय पर्वतेशाय वै नमः। नमः पवनवेगाय विरूपायाजिताय च नमः। क्लेशविनाशाय दात्रे च शुभसम्पदाम्। नमो नीलशिखण्डाय अम्बिकापतये नमः। नमः पवनरूपाय शतरूपाय वै नमः। नमो भैरवरूपाय विश्वरूपयनाय च नमः। सहस्रनेत्राय सहस्रचरणाय च नमो देववयस्यास्य वेदाङ्गाय नमो नमः। विष्टाम्बनाय शक्रस्य ब्रह्मोर्वेदाङ्कुराय च चराचराधिपतये शमनाय नमो नमः। सलिलास्यलिङ्गाय उगान्ताय नमो नमः। नमः कपालमालाय कपालसूत्रधारिणे नमः। कपालहस्ताय दण्डिने गदिने नमः। नमस्त्रैलोक्यनाथाय पशुलोकतरताय च नमः। खड्गाग्रहस्थाय प्रथमातिहराय च